नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। विकसित भारत यात्रायाः नाडिगशिलाः भवन्ति वन्दे भारत यानानि इति प्रधानमन्त्री श्री नरेंद्र मोदी महोदयः प्रास्तौत्। वाराणसी नगरात् ऑनलाइन द्वारा महाशयः अयं चतुर्णां वन्दे भारत यानानाम् उद्घाटनं कृतवान् अस्ति। विदेशिनः अपि वन्दे भारत यानदर्शने अद्भुतपरतन्त्राः भवन्ति इति सः प्रास्तौत्। नमो भारत, अमृत भारत प्रभृतीनि नूतन वन्दे भारत यानानि समीपकाले एव आगच्छेयुः। आगामिनि परम्परार्थमेव एतानि यानानि लक्ष्यीकुर्वन्ति च। प्रयागराज, अयोध्या, हरिद्वार, चित्रकूट, कुरुक्षेत्रं प्रभृतीनि आत्मीय केन्द्राणि वन्दे भारत शृङ्खलाद्वारा परस्परं बद्धानि सन्ति। पैतृक नगराणि च देशीय पुरोगत्याः प्रतीकहेतुकं भवन्ति इति च श्री नरेंद्र मोदी प्रस्तौति स्म। उद्घाटन समये समागतान् छात्रान् प्रति श्री नरेंद्र मोदी भाषणं कृतवान्। भारतराष्ट्रे वन्दे भारत रेल्यानानां संख्याः 6,100 आगच्छन्ति स्म। यूपी मुख्यमंत्री योगी आदित्यनाथः रेल्यानमन्त्री श्री अश्विनी वैष्णव च सन्निहितौ स्तः। निरोधित भीकरसङ्घटनायाः पॉपुलर फ्रंट इति संघस्य 67 कोटी रूपयाः स्थावर जंगम वस्तुनः एन्फोर्समेंट संघेन अग्रहीत्। ट्रस्ट संघानां SDPI संघस्य च अधीनतायां वर्तमानस्य 8 स्थावर जंगम वस्तुनः एव ED संघः अगृह्णन्। इत्थं पॉपुलर फ्रंट संघस्य आहत्य 130,100 कोटी रूप्यकाणां निगृहीत वस्तुषु मलप्पुरम जिल्लायाः ग्रीन वाली हरितम फाउंडेशन, आलप्पुഴ पन्तളം विद्याभ्यास सामूहिक चैरिटेबल ट्रस्ट, वयनाड इस्लामिक कल्चरल ट्रस्ट, आलुव पेरियार वाली चैरिटेबल ट्रस्ट च अंतर्भवन्ति। धन्यवादः।